మొదలు పెడదామా? चिदाकाशे सदा भासति भासति न उदेति न अस्तमेति कथं संध्याम् उपासते. उत्तम उत्तम. जीवेश्वरयोः सन्धिः सर्वदा अस्ति, जीवजगतः सन्धिः सर्वदा अस्ति. अतः जन्ममरणसन्धिः अपि सदा सर्वदा अस्ति. अतः सन्धिकाले कर्तव्यं वन्दनं सन्ध्यावन्दनमिति जन्ममरणसन्धिकालमिति कृत्वा जीवजगन्मध्ये सन्धिः इति कृत्वा जीवब्रह्ममध्ये सन्धिः इति कृत्वा सन्ध्यावन्दनं सर्वदा विधीयते. भो आपोजिट्. किं करोति? लिंक् शेर् कर्तुं प्रयत्नं कुर्वन् अस्मि जूम् मध्ये, परन्तु कार्यकर्तृगणे अपेक्षितम्. आरम्भं कुर्मः वा? आम्. विष्णवे. अस्तु. वाट्साप् गणे कार्यकर्तॄणां वाट्साप् गणे अस्ति तत्र पुस्तकम्. आमां प्रेषितं, परन्तु जूम् मध्ये शक्यते चेत् करोतु भगिनि. अहं शेर् करिष्यामि. तत्र द्वितीयम् आरण्यकं पेज् 89 तः प्रारप्स्यते. सत्यं सत्यं सत्यम्. अहं तत्र शेर् करिष्यामि. होस्ट् हेस् डिसेबल्ड् शेर् स्क्रीन् शेर्. अस्तु, एवं कुर्मः. अहं शेर् दास्यामि भवते. प्रयत्नं करोतु. अस्तु, इदानीं करिष्यामि. अस्तु. दृश्यते वा? दृश्यते. उत्तमम्. अस्तु, तर्हि इदानीं वयम् आरम्भं कुर्मः. ॐ श्रीगुरुभ्यो नमः. हरिः ॐ. एष पन्था एतत् कर्म एतत् ब्रह्म एतत् सत्यं तस्मान्न प्रमाद्येत् तन्नातीयात् नैहत्यायन् पूर्वे ये अत्यायंस्ते परा बभूवुः. एवं द्वितीयारण्यकस्य प्रथमारण्यस्य प्रथमं वचनम्. अत्र तु सायणभाष्यस्य ग्रन्थः पुरतः दृश्यते. सायणभाष्यानुरोधेन सर्वोऽपि विचारः तदर्थं पर्याप्तः समयः न स्यात्, किञ्च अनुरोधेन विचारं कुर्मः. तत्रैव विशिष्य यतो हि समग्रं द्वितीयारण्यकम् उपनिषत्पदवाच्यम् इति मध्वाचार्याः उक्तवन्तः. मध्वसम्प्रदाये महैतरेयोपनिषत् इति नाम्ना समग्रं द्वितीयारण्यकं गृह्यते. अत्र च मध्वारण्यानां विशिष्यं भाष्यमपि अस्ति. अतः सायणभाष्यस्य मध्वभाष्यस्य च सहाय्येन यथामति वयम् अत्र विचारं कुर्मः. प्रथमं मूलं पश्यतु. अत्र तु भाष्यमस्ति. अत्र यत् पृष्ठं दृश्यते, एष पन्था एतत् कर्म एतद् ब्रह्म एतत् सत्यं तस्मान्न प्रमाद्येत् तन्नातीयात् नैहत्यायन् पूर्वे ये अत्यायंस्ते परा बभूवुः. अत्र सामान्यतः यदि वयं पश्यामः, एषः पन्थाः एतत् कर्म. पन्थाः नाम मार्गः, एषः मार्गः. तर्हि एषः मार्गः नाम किं, कः मार्गः? तर्हि अग्निमीळे पुरोहितम् इतः आरभ्य
ಯತ್ರ ಮಹಾವ್ರತಂ ಸಮಾಪ್ಯತೆ ತಾವತ್ಪರ್ಯಂತಂ ಸರ್ವಾಣಿ ಕರ್ಮಾಣಿ ಯತ್ರ ಅನುಷ್ಠಿತಾನಿ ಭವಂತಿ ಸಹ ಮಾರ್ಗಃ ಏಷಃ ಪಂಥಃ ಇತಿ ಪದೇನ ಏತತ್ ಕರ್ಮ ನಾಮ ಇಮಾನಿ ಸರ್ವಾಣಿ ಕರ್ಮಾಣಿ ಏವ ಮನುಷ್ಯಸ್ಯ ಕರ್ಮ ತತ್ ಸಮಾಪ್ತಂ ಇದಾನಿಂ ವಯಂ ಅಗ್ರೆ ಏತದ್ ಬ್ರಹ್ಮ ಏತತ್ ಸತ್ಯಂ ಇತಃ ಪರಂ ಅಗ್ರೆ ಯದ್ ವದಾಮಃ ಅಗ್ರೆ ಯದಸ್ತಿ ನಾಮ ದ್ವಿತೀಯಾರಣ್ಯಕೆ ತೃತೀಯಾರಣ್ಯಕೆ ತದ್ ಬ್ರಹ್ಮ ಅಸ್ತಿ ತತ್ ಸತ್ಯಂ ಅಸ್ತಿ ತಸ್ಯ ವಿಚಾರಂ ಕುರ್ಮಃ ಇತಿ ತಾತ್ಪರ್ಯ ಅತ್ರ ಆರಂಭೆ एव किं वदन्ति तस्मान्न प्रमाद्येत् नाम ज्ञानब्रह्मणोः विषये प्रमादः न कर्तव्यः अत्यन्तं जागरूकतया श्रद्धया कर्माणि अपि अनुष्ठेयानि ज्ञानमपि सम्पादनीयम् इति तस्य तात्पर्यम् तस्मान्न प्रमाद्येत् तन्नातीयात् तम् अतिक्रम्य नाम एषः यः कर्ममार्गः एषः यः ज्ञानमार्गः एतद्वयं त्यक्त्वा अन्यस्य आश्रयः अपि न भवेत् अपि तु अनेनैव मार्गेण गन्तव्यम् इति तात्पर्यम् न एष पन्था एतत् कर्म एतत् ब्रह्म एतत् सत्यं तस्मान्न प्रमाद्येत् तन्नातीयात् किमर्थं तर्हि नैहत्यायन् पूर्वे ये अस्माकं पूर्वजाः ते इमं मार्गं न त्यक्तवन्तः अतः अस्माभिरपि एषः मार्गः एषः विचारश्च न त्यक्तव्यः ये त्यक्तवन्तः यदि त्यागः क्रियते यदि एषः मार्गः न आद्रियते तर्हि किं भवेत् तत्र दोषं दर्शयन्ति ये अत्यायमस्ते परा बभूवुः ये इमं मार्गम् इमं विचारं त्यक्तवन्तः दूरीकृतवन्तः ते पराभूताः आसन् तर्हि अत्र पराभवः इत्यस्य तात्पर्यं किं तदर्थम् एकं मन्त्रं दर्शयन्ति पराभूताः इत्यस्य तात्पर्यं पुरुषार्थात् भ्रष्टाः तेषां जीवने धर्मार्थकाममोक्षरूपाः ये चत्वारः पुरुषार्थाः ते पुरुषार्थाः न सिद्ध्यन्ति ते पुरुषार्थात् भ्रष्टाः भवन्ति अस्यैव अंशस्य दृढीकरणाय मन्त्रं दर्शयन्ति ऋग्वेदस्य 8मे मण्डले एकः मन्त्रः अस्ति सः एवं प्रजाः तिस्रो अत्यायमीयुः न्यन्या अर्कमभितो विविश्रे बृहद्धतस्थो भुवनेष्वन्तः पवमानो हरित आविवेशेति अस्य मन्त्रस्य तात्पर्यं वदन्ति ब्राह्मणक्षत्रियविट्शूद्राः प्रजाः एताः सर्वाः अपि प्रजाः तासां भागचतुष्टयेन विभागत्रयवर्तिन्यः तिस्रः प्रजाः चतस्रः प्रजाः किञ्च तेषां विभागाः त्रयः सन्ति इति तिस्रः प्रजाः इति प्रजाः तिस्रो अत्यायमीयुः इति मन्त्रे आगतम् वैदिकमार्गश्रद्धारहिताः सत्याः अत्र सायणभाष्यं पठतु वैदिकमार्ग
किञ्चिदग्रे किञ्चिदग्रे हा क्षणं हा उपरि उपरि एव उपरि एव इतोपि हा हा अत्रैव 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 हा ब्राह्मणक्षत्रियविट्शूद्राः प्रजाः तासां भागचतुष्टयेन विभागत्रयवर्तिन्यः तिस्रः प्रजाः वैदिकमार्गश्रद्धारहिताः सत्यः वैदिकमार्गे यादृशी श्रद्धा आवश्यकी तादृश्याः श्रद्धायाः अभावेन यथोक्तस्य मार्गस्य अत्यायम् अतिक्रमम् इयुः त्यागं कृतवन्त्यः तत्कथं तदर्थम् अग्रे वदन्ति लोके हि गुरुशास्त्रोपदेशरहितानां बाहुल्यम् उपलभ्यते तत्प्रसिद्धिद्योतनार्थः शब्दः लोके अपि यदि सामान्यतया वयं पश्यामः तर्हि येषां श्रद्धा गुरुवाक्ये शास्त्रवाक्ये यथावद्भवति तादृशाः अल्पाः एव दृश्यन्ते अधिकास्तु गुरुशास्त्र उपदेशरहिताः एव दृश्यन्ते अथवा तत्र श्रद्धारहिताः एव दृश्यन्ते अधिकानां कृते शास्त्रस्य उपदेशः गुरूणाम् उपदेशः सुकरः अपि न भवति सुलभः अपि न भवति चतुर्थभागे अवस्थितानां प्रजानां मध्ये अन्याः काश्चित् प्रजाः तर्हि तिस्रः प्रजाः कष्टम् अनुभवन्ति एकविधा प्रजा एव उत्तमं फलं लभते मंत्रे तदस्ति बृहद्धतस्थौ भुवनेष्वन्तः पवमानो हरित आविवेश अन्या अर्कम् अभितः विविश्रे ये पुनः वैदिकं मार्गम् आश्रित्य गुरुवाक्यानुसारेण शास्त्रवाक्यानुसारेण जीवन्ति चलन्ति ते तु अर्चनीयम् अग्निम् अभितः निविविश्रे निविष्टाः तदुपासने प्रवृत्ताः नाम यथा वेदः वदति यथा वेदः उपदिशति तथा प्रतिनित्यं प्रातः सायं ब्रह्मचारिणः अग्निकार्यं गृहस्थाः उपासनम् अग्निहोत्रं मध्याह्ने पंचमहायज्ञाः एवं रूपेण अग्नौ श्रद्धां कुर्वन्ति अग्नि उपासने प्रवृत्ताः भवन्ति अग्नेः उपासनं त्रैवर्णिकानां कृते मुख्यम् इति शास्त्रस्य तात्पर्यम् तदर्थमेव गुरुरग्निर्द्विजातीनां द्विजातीनां गुरुः अग्निः नित्यं सेव्यः अग्निः तस्मादेव पाणिग्रहणादि गृह्यं परिचरेत् एवं नियमाः सन्ति ते जनाः ये नित्यं परमात्मानम् उपासन्ते ते कथं भवन्ति तर्हि अग्रे मन्त्रः तत्रैव बृहद्धतस्थौ भुवनेष्वन्तः पवमानो हरितः विवेश भुवनेषु अन्तः सर्वेषु लोकेषु मध्ये बृहत् प्रौढं सर्वजगत्प्रकाशकं प्रसिद्धम् आदित्यमण्डलं तस्थौ ते लोकाः भुवनेषु अन्तः यद् बृहत् अस्ति तद् बृहत् नाम सूर्यमण्डलं स्व उपासनया ते सूर्यमण्डलं प्रविशन्ति तन्मण्डलवर्तिनमपि अन्याः काश्चित् प्रजाः अभितः निविष्टाः इत्यन्वयः सर्वाः अपि प्रजाः पवमानो हरित आविवेश पवमानः इत्युक्तौ वायुः
जगतः शुद्ध्यर्थं सर्वदा यः संचरति सः वायुः एव पवमानपदवाच्यः हरितः सर्वाः दिशः आविवेश सः वायुः सर्वत्र व्याप्तः अस्ति तमपि अन्याः अभितः निविष्टाः इत्यन्वयः नाम अन्याः अपि प्रजाः तं वायुम् आश्रित्य एव जीवन्ति याः प्रजाः पराभूताः ताः पवमानम् आश्रित्य जीवन्ति याः प्रजाः पुनः एष पन्था एतत् कर्म एतत् ब्रह्म एतत् सत्यम् इति यथार्थतया अङ्गीकृत्य वेदप्रतिपादितमार्गेण वेदप्रतिपादितानि कर्माणि कुर्वन्तः जीवन्ति ते तु आदित्यलोकं गच्छन्ति एवं प्रकारेण अस्मिन् मन्त्रे कथितमस्ति अस्यैव मन्त्रस्य पुनः एकैकं पादं स्वयं वेदः एव व्याख्याति प्रजाः तिस्रो अत्यायमीयुरिति यावैता इमाः प्रजास्तिस्रः अत्यायमायन् तानि इमानि वयांसि वङ्गावगधाश्चेरपादाः श्रद्धारहिताः याः प्रजाः वेदमार्गं त्यक्तवत्यः तासां का गतिः तर्हि वेदः एव वदति तानि इमानि वयांसि वङ्गावगधाश्चेरपादाः ताः प्रजाः नाम ते लोकाः कुत्र गच्छन्ति तर्हि वयांसि पक्षिणः काकगृध्रादयः आकाशे दृश्यन्ते नाम वायसयोनो गृध्रयोनो जायन्ते अथवा वङ्गाः अग्रे सोऽयं पक्षिसङ्घः त्रिविधानां प्रजानाम् एकः भागः नाम ये पराभूताः पराभूतेषु केचन पक्षियोनो जायन्ते अन्ये किं भवन्ति तर्हि वङ्गाः वनगताः वृक्षाः अवगधाः भवन्ति वङ्गपदेन वन्यवृक्षाः ग्राह्याः वने ये वृक्षाः भवन्ति ते वङ्गपदवाच्याः ये वैदिकं मार्गं त्यजन्ति ते वनेषु अरण्येषु वृक्षरूपेण भवन्ति अवगधाः अवन्ति मनुष्यादीन् रक्षन्ति तैः गृध्यन्ते अभिकाङ्क्षन्ते इति व्रीह्यवाद्याः ओषधयः अवगधाः केचन वन्यवृक्षाः भवन्ति अन्ये अवगधाः भवन्ति अवगधाः इति एकं पदम् अस्य अर्थः कथं पश्यतु सामान्यतः संस्कृते कुत्रापि एवं पदानि न दृश्यन्ते रामायण भारत भागवतादिषु अपि न दृश्यन्ते अन्येषु शास्त्रेषु अपि न दृश्यन्ते केवलं वैदिकसाहित्ये एव एवं पदानि दृश्यन्ते अवगधः अवगधः इत्यस्य अर्थं वदन्ति सायणाचार्याः अवन्ति मनुष्यादीन् रक्षन्ति तैः गृध्यन्ते अभिकाङ्क्षन्ते इति अवगधः गृध्यन्ते मनुष्यादीन् रक्षन्ति रक्षणं तथा च काङ्क्षा तथा च गृध्यन्ते गृधु अभिकाङ्क्षाय गृध्यन्ते अभिकाङ्क्षन्ते सत्यं गृध्यन्ते इत्यस्यैव अर्थः अभिकाङ्क्षन्ते तर्हि अवन्ति अभिकाङ्क्षन्ते अर्थद्वयेन अवगधः इति शब्दः जातः तर्हि अवगधपदवाच्यः कः तर्हि अन्नसमूहः व्रीहयः यवाः व्रीहयश्च मे यवाश्च मे माषाश्च मे तिलाश्च मे मुद्गाश्च मे एवं ये भक्ष्यपदार्थाः धान्यानि इति वयं वदामः तानि धान्यानि अवगधपदवाच्यानि ये वैदिकं मार्गं त्यजन्ति वैदिकानि कर्माणि न कुर्वन्ति तेषु केचन वने वृक्षरूपेण जायन्ते केचन एवं धान्यरूपेण जायन्ते अवगधरूपेण जायन्ते सा एका योनिः
सः अयम् ओषधिवनस्पतिरूपः प्रजानां द्वितीयः राशिः भूमौ वर्तते। प्रजानां कश्चन भागः एवं प्रकारेण भूमौ जायते। गुरुधु अभिकाङ्क्षायाम् इति धातोः गधशब्दनिष्पत्तिः सः अयम् ओषधिवनस्पतिरूपः प्रजानां द्वितीयः राशिः भूमौ वर्तते मूले एव अस्ति। पुनः तृतीयः भागः इरपादाः वङ्गावगधाश्चेरपादाः इरपादाः अथवा उरपादाः। इरपादाः इत्यस्य अर्थः सर्पाः भूबिलवासिनः स्वयं तृतीयः राशिः। तदेतत्प्रजात्रयं वैदिकातिक्रमदोषजन्यं नरकम् अनुभवति। तस्मात् न प्रमाद्येत्। अतः वैदिकः मार्गः न त्यक्तव्यः इति तात्पर्यम्। एवं प्रथमस्य पादस्य व्याख्यानं स्वयं वेदः एव करोति। तदर्थमेव वेदस्य व्याख्यानं वेदः इति महेशयोगिनः वाक्यम् अत्र सङ्गच्छते। पश्यतु, प्रजाः तिस्रो अत्यायमीयुः इत्यस्य व्याख्यानम् अस्माभिः कर्तुं न शक्यते। तस्मात् तद्व्याख्यानमपि स्वयं वेदः एव करोति। प्रजाः तिस्रो अत्यायमायुरिति यावयिता इमाः प्रजाः तिस्रः अत्यायमायं स्थानीयमानि वयांसि वङ्गावगधाश्चेरपादाः। तदपि वयं न जानीमः इति कृत्वा तस्य व्याख्यानं सायणः करोति। सायणस्य व्याख्यानमपि वयं न जानीमः, तदर्थं मादृशाः जल्पन्ति। अथवा अन्ये केचन वक्रीकृत्य किमपि आङ्ग्लभाषायां वा अन्यासु भाषासु वा लिखन्ति। वयं तु न पश्यामः, वयं तु न पठामः। तस्मात् संस्कृतं पठनीयम्। अस्तु, इदानीं द्वितीयः पादः न्यन्या अर्कमभितो विविश्रे इति द्वितीयः पादः मन्त्रस्य। तस्य व्याख्यानमपि वेदः एव करोति। ताः इमाः प्रजाः अर्कमभितः निविष्टाः इममेवाग्निम्। यः अत्र अग्निः आहवनीयः दक्षिणाग्निः गार्हपत्यः तेन रूपेण ते जायन्ते। अथवा अयमेव अर्चनीयत्वात् अर्कः अर्चनीयः एषः इति कृत्वा अर्कपदवाच्यः। तर्हि कः अर्चनीयः? आहवनीयः अर्चनीयः, गार्हपत्यः अर्चनीयः, दक्षिणाग्निः आहवनीयः। तर्हि तेन रूपेण चतुर्थः प्रजाभागः दृश्यते। इदानीं तृतीयपादस्य व्याख्यानं कुर्वन्ति। बृहद्धतस्थो भुवनेष्वन्तरिति अद उ एव बृहद्भुवनेष्वन्तरसावादित्यः। अत्र बृहत् शब्दवाच्यः आकाशे दृश्यमान सूर्यमण्डलम्। आकाशे दृश्यमानं सूर्यमण्डलं बृहत्पदवाच्यम्। सर्वजगत्प्रकाशकत्वेन प्रौढत्वात् तेन च मण्डलेन तत्रावस्थितः असौ आदित्यः उपलक्षितः। तन्मण्डलरूपेण तत्र यः स्थितः अस्ति आदित्यः सः अत्र बृहद्धतस्थो भुवनेष्वन्तः इति तृतीयेन पादेन स्पष्टः भवति। एषः एव परमात्मा, सः एव उपास्यः। अग्निः उपास्यः अथवा एषः आदित्यमण्डलस्थः सूर्यमण्डलस्थः आदित्यः उपास्यः। अथवा चतुर्थपादे यस्य वर्णनमस्ति पवमानो हरित आविवेश सः वा उपास्यः। नाम अग्निः सूर्यः वायुः एते त्रयः देवाः उपास्याः। एतेषां यः उपासनं करोति सः देवतास्वरूपो भवति। यस्य उपासनं करोति तत्स्वरूपं भजते इति कृत्वा तेषाम् अधोगतिः न भवति। किञ्च ये वैदिकं मार्गं त्यजन्ति ते तु वङ्गाः भवन्ति, अवगधाः भवन्ति, इरपादाः भवन्ति। अन्ये एवं प्रकारेण अग्निरूपेण केचन दृश्यन्ते, सूर्यमण्डले आदित्यरूपेण केचन दृश्यन्ते, अन्तरिक्षे वायुरूपेण केचन जीवन्ति। एवं प्रकारेण
चतुर्थपादस्य व्याख्यानं पवमानो हरित आविवेशेति वायुरेव पवमानः दिशो हरित आविष्टः पादप्रक्षालननिष्ठीवनादिप्रदेशस्य दोषणेन शोषणेन शुद्धिहेतुत्वात् अयं वायुः एव पवमानः इति उच्यते। वयं जलेन पादप्रक्षालनं कुर्मः, कुत्रचित् निष्ठेवनं कुर्मः, कुत्रचित् अन्यत् किमपि त्यजामः, तेन सा भूमिः तज्जलं दूषितं भवति। तस्याः भूमेः तस्य जलस्य शुद्धिः कथं भवति? अस्माभिः तु दूषितं कृतं, तस्य शुद्धिः वायुः करोति। वायुः तत्सर्वमपि शुद्धं करोति दूषितं पदार्थजातम् इति कारणेन वायुः पवमानपदवाच्यः भवति। प्राच्यादिदिशः तत्तत्कर्मसु विहिताः सत्यः अनुष्ठानवैकल्यं हरन्ति इति हरिच्छब्देन उच्यन्ते। अत्र हरितः इति शब्देन सर्वाः दिशः, तर्हि हरिच्छब्दः कथं तस्य निष्पत्तिः? हरन्ति इति हरित्। कथञ्चित् हरिशब्दे अपि हरति इति हरः, हरति इति हरिः, तेनैव हरिच्छब्देन हरित् शब्दः आगतः। हरितः नाम दिक्षु आविष्टः, पवमानः दिशः आविष्टः। वायुरेव पवमानः दिशः हरित आविष्टः। वायोः दिक्षु संचारात् तत्र आविष्टत्वं। सर्वासु दिक्षु वायुः संचरति, अतः सर्वदिक्षु प्रविष्टः वायुः इति कथितुं शक्यते। एवं वैदिकातिक्रमं कृतवत्याः प्रजाः त्रिविधाः अपि पक्ष्यादिरूपेण नरकजन्मानुभवन्ति। अत्र पश्यन्तु, ये वङ्गाः भवन्ति, ये अवगधाः भवन्ति, ये इरपादाः भवन्ति, तेषां कृते कथितं नरकजन्मानुभवन्ति। तर्हि नरकः इत्युक्तौ उपरिष्टात् कश्चन अन्यः लोकः इति न, अत्रैव इति वेदस्य तात्पर्यं। केवलम् अत्र इति न, वेदे अन्ये अपि मन्त्राः सन्ति यत्र स्पष्टं भवति नरकः न्यरकः, नरकं न्यरकं नीचैर्गमनं नास्मिन् रमणो स्थानम् अल्पमप्यस्ति इति वा इति निरुक्तशास्त्रे यास्काचार्यः एकस्य मन्त्रस्य व्याख्यानं कुर्वन्ति। दशमे मण्डले कश्चन मन्त्रः अस्ति, तस्य मन्त्रस्य व्याख्यानावसरे वदन्ति नरकः इत्युक्तौ उपरिष्टात् कश्चन लोकः इति न, अत्रैव। तस्मात् स्वर्गः अपि अत्रैव, नरकः अपि अत्रैव। या अवनतिः, या अधोगतिः, सः एव नरकः। एवं प्रकारेण वैदिकमार्गातिक्रमणं ये कुर्वन्ति ते त्रिविधं नरकम् अनुभवन्ति। चतुर्थभागिन्यः, यः चतुर्थः भागः नाम ये वैदिकमार्गाणि आचरन्ति, श्रद्धायुक्ताः सत्यः उत्तमलोकप्राप्त्यर्थम् अग्निवायुवादिदेवताः उपासते। एवं हानिवृद्ध्योः मन्त्रेणोक्तत्वात् वैदिकम् एतं बन्धानं सर्वथा नातिक्रामेत् इत्यर्थः। तस्मात् वैदिकमार्गस्य त्यागेन हानिः, वैदिकमार्गस्य अनुष्ठानेन अभिवृद्धिः, एतद्वयं वेदः एव मन्त्रे स्पष्टतया निर्दिश्यति। अतः एषः मार्गः न त्याज्यः। एवम् अत्र अस्याः विद्यायाः, अस्याः उपनिषदः आरम्भः कृतः। एषः प्रथमः खण्डः। ऐतरेय महैतरेयोपनिषदः प्रथमाध्यायस्य प्रथमः खण्डः। एवं संक्षेपेण अस्माभिः इदानीं चिन्तितः। अस्य विशिष्टं व्याख्यानं पुनः
मध्वाचार्यैः कृतं वर्तते, तत् सावकाशं पठितुं शक्यते। सायणाचार्याः अपि आरम्भे उपक्रमरूपेण बहु व्याख्यानं कृतवन्तः। तस्यापि चिन्तनं यथावकाशं कुर्मः। प्रथमखण्डस्य चिन्तनेन अद्यतनं पाठम् अद्यतनं विचारं वयं समापयामः। या मुख्या प्राणविद्या अस्मिन् आरण्यके प्रतिपादिता अस्ति, सा प्राणविद्या प्राणम् उक्थम् इति शब्देन व्यवहृत्य प्रवर्तते। उक्थमिति वै प्रजा वदन्ति इति द्वितीयस्य खण्डस्य आरम्भः। तर्हि किं तस्य उक्थत्वं, तस्य के गुणाः, तस्य किं स्वरूपं, तस्य आधिभौतिकं रूपं किम्, आधिदैविकं रूपं किम्, आध्यात्मिकं रूपं किं, प्रत्येकस्य शरीरे विद्यमानं तस्य स्वरूपं कीदृशं, सर्वत्र विद्यमानं तस्य स्वरूपं किम् उक्तस्य, सः विचारः यः अस्मिन् प्रथमे अध्याये द्वितीयखण्डप्रभृति अग्रे अस्ति, तं विचारं वयं श्वः कुर्मः। अद्य अत्र समापयामः। यथामति अहम् अत्र एतावता उक्तवान्। अत्र न्यूनाधिकं कृपया सर्वे विचिन्त्य सूचयन्तु। तदनुसारेण किञ्चित् परिवर्तनं वा समासः वा व्यासः वा कृत्वा वयम् अग्रे गच्छामः। सर्वेभ्यः धन्यवादाः। एवं प्रकारेण वेदार्थस्य विचारः अस्माकं श्रेयसे भूयात् इति भगवन्तं प्रार्थ्य, सायणानां या भाषा, तेषां या प्रार्थना, तां प्रार्थनां तथा च सम्प्रदायगतां प्रार्थनाम् उक्त्वा अहं विरमामि। आदौ सायणाचार्याः प्रत्येकस्यापि प्रवचनस्य अन्ते एकां प्रार्थनां वदन्ति। ते वदन्ति, वेदार्थस्य प्रकाशेन तमोहार्दं निवारयन् पुमर्थांश्चतुरोदेयात् विद्यातीर्थो महेश्वरः। तथैव सम्प्रदाये वयम् आबाल्यात् यां प्रार्थनां पठितवन्तः सा एवमस्ति। शास्त्रं शारीरमीमांसा, देवस्तु परमेश्वरः, आचार्याः शङ्कराचार्याः सन्तु मे जन्मजन्मनि। ओम स्वस्ति। संस्कृतभारती परंपरायां या प्रसिद्धा प्रार्थना, तया प्रार्थनया अद्यतनं सत्रं समापयामः। काश्चन सूचनाः सन्ति चेत् वदतु इति अस्य सर्वस्यापि वैदिकमहोत्सवस्य प्रधानसंयोजकः वा व्यवस्थापकः वा वेम्पटी प्रभुकिरण महोदयः, तं वदामि यदि काश्चन सूचनाः सन्ति चेत् वदतु। श्वः प्रातः सन्ध्यावन्दनोत्तरं देवतार्चनं, ततः परं पारायणस्य आरम्भः। सन्ध्यावन्दनोत्तरं प्रायः 7:30 8 एवं चिन्तयतु। सायङ्काले किञ्चित् शीघ्रम् आरम्भं कुर्मः। एतावान् विलम्बः यथा न भवेत् तथा समापयामः। अधिकान् जनान् सूचयन्तु। अत्र यदि आगच्छन्ति तर्हि उत्साहः भवति, वातावरणमपि निर्मितं भवति। संस्कृतभारत्याः इदं भवनं पदमिति अस्मिन् प्रान्ते ये संस्कृताभिमानिनः, संस्कृतार्थं सेवानिरताः, ते सर्वे श्रद्धया श्रमेण दानेन च इदं सम्पादितवन्तः।
अत्यन्तम् उत्तमं समीचीनं इदं भवनं पदम् इति नाम्ना अत्र अस्माकं पदं यत् परमं पदं जीवनस्य लक्ष्यमस्ति तत् प्रापकं भवेत् तदर्थं पुनः पुनः पदे आगमनमपि सर्वे चिन्तयन्तु इति निवेदयामि। इदानीं शान्तिमन्त्रं पठित्वा समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। जयतु भारतं, जयतु संस्कृतं। शुभरात्रिः। धन्यवादाः। शुभरात्रि।